हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 17. दिनम्। अत्र वयं द्वितीयाध्याये वयं स्मः। तत्र आदौ सञ्जयस्य श्लोकः, ततः परं भगवतः श्लोकद्वयं भवति। तत्र वस्तुतः भगवान् एतत् सर्वं अयुक्तं वर्तते, समीचीनं न वर्तते। किमर्थम् अथवा कुतः किमर्थम् एतत् कश्मलं चिन्तनम् आगतं भवति। एतत्तु अनार्यजुष्टं वर्तते, अस्वर्ग्यमस्ति, अकीर्तिकरमस्ति इति भगवान् उक्तवान्। तथा एतत् क्लैब्यमपि त्यक्त्वा युद्धार्थम् उत्थाय युद्धार्थं सिद्धः भव इति कृष्णः उक्तवान्। ततः परम् अर्जुनः पुनः एतदेव तत्र अर्जुनस्य श्लोकाः भवन्ति। तत्र पुनः अर्जुनः पुनः संक्षेपरूपेण स्वविषादं प्रकटीकरोति। तत्र वस्तुतः किं वदति, अहं भीष्मं द्रोणं च हन्मि, इत्युक्ते प्रतियोत्स्यामि इषुभिः इति उक्तवान्। यतः तौ उभौ अपि पूजार्हौ स्तः, तौ अहं कथं मारयामि इति तस्य प्रथमं श्लोकः। ततः परं तत्र 4 श्लोकाः भवन्ति। तत्र पुनः स एव विषयः वस्तुतः वदामश्चेत्, गुरून् महानुभावान् अर्थकामान् गुरून् हत्वा वयं कथं जीवामः, तदपेक्षया वयं भिक्षाटनमेव कुर्मः, तदेव वरम् इति सः द्वितीये श्लोके वदति। पुनः अत्र अद्य वयं तृतीयश्लोकं पश्यामः अर्जुनस्य। अत्र एतत् स्मर्तव्यम्, अत्र इमे 5 श्लोकाः अपि संक्षेपरूपेण एव भवन्ति, अर्जुनस्य विषादः कथम् अस्ति इत्येवं। तथा तत्र तेषु 5 श्लोकेषु तत्र 4 श्लोकाः ये सन्ति, तत्र वृत्तं भिन्नं वर्तते। अत्र त्रिष्टुप् इति छन्दः तत्र वर्तते। यतः तत्र यत्र यत्र भगवद्गीतायां विषयः भिन्नः अथवा यत्र अस्माभिः अवधातव्यः विषयः भवति शास्त्ररीत्या, तत्र सर्वत्र अपि एतादृश छन्दोभेदः भवति इति ज्ञेयम्। अतः अत्र गुरुन् हत्वा इत्यस्मादारभ्य 4 श्लोकाः तत्र छन्दोभेदः दृश्यते। ततः परं पुनः अनुष्टुप् छन्दः एव दृश्यते। पुनः तत्र प्रथमं श्लोकं वयं दृष्टवन्तः, गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपि इह लोके, हत्वार्थकामांस्तु गुरुन्निहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। तद्वयं दृष्टवन्तः गतकक्षायाम्। अद्य वयम् अग्रिमं श्लोकं वयं पठामः। अत्र एतावत् पर्यन्तम् अत्र 4 श्लोकेषु प्रथमे श्लोके तत्र अर्जुनस्य अत्र गुरौ अथवा महानुभावेषु अर्जुनस्य संसारः अस्ति इति तत्र ज्ञायते। अत्र यद्यद् तेन प्रथमाध्याये उक्तं, इत्युक्ते संसारबलात् सः शोकम् अनुभवति, मूढः भवति, पुनः धर्माधर्मचिन्तनं कृतवान्, तत्सर्वम् अभवत्। तस्य सर्वस्य अपि मूलं तु तत्र तस्मिन् संसारः अस्ति इत्येव तत्र मूलम्। अत्र अस्मिन् श्लोके संसारः अस्ति, अतः कथम् तान् मारयिष्यामि इति सः अत्र अस्मिन् श्लोके संक्षेपेण वदति। पुनः द्वितीयं श्लोकं पश्यामः, तत्र कः विषयः इति वयं ज्ञास्यामः। द्वितीयाध्यायस्य 6. श्लोकः, न चैतद्विद्मः कतरन्नो गरीयः, यद्वा जयेमा यदि वा नो जयेयुः,
यानेव हत्वा न जिजीविषामः तेऽवस्थिता प्रमुखे धार्तराष्ट्राः। अत्र पदच्छेदः। न च एतद् विद्मः कतरत् नः गरीयः यत् वा जयेम यदि वा नो इत्युक्ते नः जयेयुः यान् एव हत्वा न जिजीविषामः ते अवस्थिताः प्रमुखे धार्तराष्ट्राः। अत्र चैतत् तत्र वृद्धिसन्धिः च ए इत्यस्य पुनः एतद् विद्मः पुनः तत्र जष्ट्वसन्धिः भवति। पुनः कतरन्नः कतरन्नः इत्यत्र अनुनासिकसन्धिः। नः गरीयः नो गरीयः इत्यत्र विसर्गस्य उत्वे पुनः गुणादेशः नो गरीयः। पुनः गरीयः यत् इत्यत्र पुनः सह एव विसर्गसन्धिः। पुनः ततः परं यत् वा तत्र यद्वा इति जष्ट्वसन्धिः। पुनः नः जयेयुः तत्र पुनः विसर्गसन्धिः यथा पूर्वमुक्तम्। पुनः जिजीविषामस्ते तत्र पुनः विसर्गस्य सत्वम्। ततः परं तेऽवस्थिताः तत्र पूर्वरूपसन्धिः भवति। अनन्तरं प्रमुखे धार्तराष्ट्राः। अस्तु, अत्र पदपरिचयं पश्यामश्चेत् विद्मः विद्मि वेत्ति इत्यस्य विद्मः इति उत्तमपुरुषस्य बहुवचनरूपं। कतरत् इत्येतत् तु किं शब्दात् डतरच् प्रत्यये कृते कतरत् इति प्रयोगः। अत्र अतिशयार्थे कतरत् इति प्रयोगः। यथा तरप्रत्ययः भवति तथा किं शब्देन तथा अन्ये सर्वनामशब्देभ्यः तत्र डटरच् प्रत्ययः भवति। समानः एव अर्थः तरप्रत्ययस्य यः अर्थः भवति स एव अर्थः अत्र कतरत् इत्यस्य अपि भवति। द्वयोः किं श्रेष्ठतरं वर्तते इत्यस्मिन् अर्थे तत्र कतरत् इति। पुनः नः इति अस्माकं षष्ठी अर्थे अत्र नः इति रूपम् अस्माकम् इति अर्थः। रूपद्वयम् अस्माकं नः इति। गरीयः इति गुरुशब्दात् पुनः इयसुन् प्रत्ययः। इयसुन् अपि द्वयोः तत्र कस्य अतिशयत्वं वर्तते इति द्योतयितुं तत्र इयसुन् प्रत्ययः उच्यते। तथा तत्र गुरुशब्दात् इयसुन् प्रत्यये कृते तत्र गरीयस् इति शब्दः सिद्ध्यति। तथा गरीयः इति प्रथमाविभक्तिरूपम्। पुनः अत्र एतत् ज्ञातव्यम्, अत्र गरीयः इत्येतत् नपुंसकलिङ्गरूपं। गरीयान् इति पुंलिङ्गरूपं। गरीयस् शब्दस्य श्रेयान् गरीयान् इत्येवं रूपाणि भवन्ति। नपुंसकलिङ्गे मनश्शब्दवत् तथा तत्र मनः यथा भवति तथा गरीयः इति नपुंसकलिङ्गरूपम्। पुनः जयेम इति विधिलिङ्गलकारः यदि वा नः पुनः अस्माकम् इत्यस्मिन् अर्थे नः शब्दः। यानेव हत्वा न जिजीविषामः अत्र जीवितुम् इच्छा जिजीविष जीवितुम् इच्छति इति सनन्तप्रत्यये कृते तत्र सन् प्रत्यये कृते इच्छार्थे तत्र जीवितुम् इच्छति इति जिजीविषति। पुनः तत्र उत्तमपुरुषे बहुवचने जिजीविषामः इति। पुनः अवस्थिताः इत्येव तद् स्था उपसर्गपूर्वके स्था धातोः ता प्रत्यये कृते अवस्थितशब्दः। पुनः प्रमुखे धार्तराष्ट्राः प्रमुखे पुरतः इत्यस्मिन् अर्थे प्रमुखे इति शब्दः। धार्तराष्ट्राः धृतराष्ट्रस्य अपत्यं पुमान् इति धार्तराष्ट्रः बहुवचने धार्तराष्ट्राः। अस्तु, शब्दपरिचयः जातः इति मन्ये। अत्र अन्वयं पश्यामश्चेत् अत्र वस्तुतः आधारवाक्यं तु अत्र मूलवाक्यं तु एतद् न विद्मः इति वाक्यं भवति। न च एतद् विद्मः इत्यत्र एतद्
न विद्मः इति वाक्यम्। अत्र विद्मः इति क्रियापदम्। विद्मः नाम जानीमः, एतद् वयं न जानीमः। अत्र वयम् इत्यस्य अध्याहारः भवति। एतद् वयं न जानीमः। वयं किं न जानीमः इति पृच्छामश्चेत् अत्र कतरत् नः गरीयः इति वयं न जानीमः। अनयोः यस्य श्रेष्ठत्वम् अथवा श्रेयस्त्वं वर्तते तद् वयं न जानीमः। अत्र पुनः इति इत्यस्य अध्याहारः भवति। अत्र वस्तुतः गरीयः न जानीमः तदेव वाक्यं स्यात्, परन्तु अत्र एतद् इति कारणेन, एतद् अस्ति इति कारणेन तत्र इति शब्द अध्याहारः क्रियते। अत्र गरीयः कतरत् नः गरीयः इति एतद् न जानीमः। अत्र कतरत् नः गरीयः नाम अस्माकं कृते कतरत् गरीयः। सो अनयोः द्वयोः किम् उत्तमतरं वर्तते इति वयं न जानीमः। अत्र उत्तमतरम् इत्यस्मिन् अर्थे गरीयशब्दः यद् श्रेयः वर्तते अथवा यद् श्रेयस्तरं वर्तते तद्वयं न जानीमः। अत्र गुरुशब्दस्य अर्थः यद् उत्तमम् इत्यस्मिन् अर्थे तत्र भवति। पुनः कतरत् इत्येतत् किम् इत्यस्मिन् अर्थे एव तत्र कतरत् शब्दः भवति। अत्र किं श्रेष्ठम् अथवा किं श्रेयस्करं क्षम्यतां किं श्रेयस्तरं वर्तते इति वयं न जानीमः। अत्र पुनः गरीयः इत्यत्र इयसुन् प्रत्ययः अस्ति इति कारणेन सर्वदा उभयोः तद् उत्तमतरम् इत्यस्मिन् अर्थे एव तद् भवति। अत्र बहुषु न उभयोः एव। सो बेस्ट् अमाङ्ग् आर् बेटर् अमाङ्ग् दीस् टु आर् नाट् सुपर्लेटिव् डिग्री। सो तथा भवति। पुनः कतरत् इत्यत्र दटरच् प्रत्ययः स्वार्थे एव भवति। अत्र किं शब्दात् अत्र किं गरीयः इत्येव तत्र अर्थः। अत्र किम् इत्यस्मिन् अर्थे तत्र कतरत् इति दटरच् प्रत्ययः कृतः। अत्र वस्तुतः अनयोः पुस्तकयोः किम् उत्तमतरं वर्तते इति वयं पृच्छामः। So what is the good book among these two? So अनयोः पुस्तकयोः किम् उत्तमतरं वर्तते तथा वक्तुं शक्नुमः। अथवा अनयोः पुस्तकयोः कतरत् उत्तमतरं वर्तते इत्यपि वक्तुं शक्नुमः। यदा वयं कतरत् इति वदामः तदानीं स्वार्थे अपि प्रयोक्तुं शक्नुमः, अथवा इतोपि प्रकर्षेण अनयोः उत्तमतरं किम् अस्ति इति प्रकर्षेण वक्तुमपि तत्र दटरच् प्रत्ययः भवति इति ज्ञेयम्। अतः अत्र प्रकर्षेण सः तस्य जिज्ञासा महती वर्तते अर्जुनस्य, तदानीं तत्र प्रकर्षेण तद् दर्शयितुं सः तथा प्रयोगं करोति इति अपि वयम् अवगन्तुं शक्नुमः। अतः कतरत् अस्माकं गरीयः इति एतद् वयं न जानीमः इति अर्जुनस्य वाक्यम्। अत्र पुनः अत्र इयसुन् प्रत्ययः इति कारणेन अनयोः इति अत्र अध्याहारः करणीयः। अनयोः कतरत् नः गरीयः इति एतद् न जानीमः। अत्र अनयोः नाम कयोः द्वयोः इति पृच्छामश्चेत् तत्र उत्तरं तु द्वयमस्ति। एकं तु यद्वा जयेम इति एकं, यदि वा नो जयेयुः इति अपरम्। यद् वयं जयं प्राप्नुमः अथवा यदि ते जयं प्राप्स्यन्ति, अतः यदि वयं जयं प्राप्स्यामः अथवा ते जयं प्राप्स्यन्ति, एतद् द्वयमस्ति। Say after a war, either we will win or they will win. So out of these two, which one is better? We don't know. So that's what he says. अत्र एकं ज्ञातव्यं, यदि वा
नो जये क्षम्यतां यदि वा जयेमा यदि वा क्षम्यतां यद्वा जयेमा यदि वा नो जयेयुः इत्यत्र either if we win or if they win, what is best out of these two? That's what he's trying to know actually. सत्र तेन किं चिन्तितं वर्तते, तेन युद्धं करणीयं वा न वा एव तस्य चिन्तनम्। अत्र युद्धकरणात् परं तत्र जयः वा अजयः वा एतत् चिन्तनं तस्य नास्ति। तस्य चिन्तनं किम् अस्ति, कीदृशं वर्तते, यदि अहं युद्धं करोमि अवश्यं मम जयः भवति इत्येव तस्य चिन्तनं। युद्धात् परं तस्यैव जयः भवति इति तस्य चिन्तनम्। अत्र प्रश्नः तस्य किं भवति, युद्धं करणीयं वा, मया युद्धं करणीयं वा, अथवा तैः अहं यदि हन्ये तदेव वरं वा इति तस्य प्रश्नः अत्र। अतः यदि नः जयेयुः, यदि ते अस्मान् जयेयुः तद्वरं वा, अथवा यदि वयं जयेम तन्नाम यदि वयं तान् हत्वा जयं प्राप्नुमः तद्वरं वा इति सः निर्णेतुम् अत्र इच्छति। अतः यद्वा जयेम यदि वा नो जयेयुः, अत्र नो इत्यत्र द्वितीयाविभक्तौ अत्र नः इति शब्दप्रयोगः। अतः यदि वा अस्मात् जयेयुः इति तत्र अन्वयः भवति। पुनः तत्र किमर्थम् अस्माकं कृते जयस्य अफलत्वं वर्तते इति पृच्छामः चेत् तत्र एतद् वदति, यान् हत्वा इत्युक्ते अत्र अस्माकं पुरतः ते धार्तराष्ट्राः सन्ति, तान् हत्वा वयं जीवितुं न इच्छामः, ततः परं जीवनम् अपि तत् प्रयोजनवत् न भवति। अतः उभयोः अपि साम्यत्वं वर्तते। So they both are equal, even if we win or if they win, both are equal. So अतः out of these two, which one is good, we don't know. तत्र बहुवचने एव तत्र प्रयोगः तेन क्रियते। स यानेव हत्वा न जिजीविषामः ते एव धार्तराष्ट्राः प्रमुखे अवस्थिताः, तस्मात् यद्वा जयेम यदि वा नः जयेयुः अनयोः कतरत् नः गरीयः इति एतत् वयं न जानीमः। So even after killing them, there is we will not like to live. So in that case, we don't know which one is good, whether to fight or die. So तथा तस्य प्रश्नः अत्र वर्तते। अत्र सूक्ष्मविषयः कः इति पृच्छामश्चेत् पूर्वतनश्लोके तस्य संसारः प्रकटीकृतः। अत्र किं भवति, तस्य मूढत्वम् अत्र प्रकटीभवति। कथम् इति पृच्छामः चेत् अत्र तस्य संसारः अस्ति, तेन शोकः मोहः जातः, तेन तत्र चिन्तनशक्तिः हीना जाता तस्य। अतः तेन किं साधु वर्तते इति निर्णयं कर्तुं तस्य शक्तिः नास्ति। तदेव अत्र अस्मिन् श्लोके ज्ञायते। अत्र न एतत् विद्मः, we don't know which one is good. So तर्हि कः अर्थः इति चेत् तेन किं साधु वर्तते इति ज्ञातुं शक्तिः तस्मिन् नास्ति। किमर्थं नास्ति, तत्र मोहवशात् तस्य शक्तिः नष्टा जाता इति तत्र अर्थः गम्यते प्रथमम्। द्वितीयं तु अस्माभिः पूर्वं दृष्टं सोपानचतुष्टयम् इति। एकं तु संसारज्ञानं, द्वितीयं तु तस्मात् मुक्षा, तृतीयं तु स्वेन किमपि कर्तुं न शक्यत्वं, चतुर्थं तु शरणागतिः इति। अत्र अस्मिन् श्लोके तस्य
तस्मिन् अशक्यत्वं वर्तते इति तत्र ज्ञायते। कीदृश अशक्यत्वम् इति तेन निर्णयं कर्तुं शक्तिः नास्ति, एतत् अत्र ज्ञायते इति कारणेन तत्र तृतीयसोपानस्य तत्र द्योतनम् अत्र भवति इति ज्ञेयम्। सो अतः किं ज्ञायते अत्र, तस्मिन् मोहः अस्ति, मोहाविष्टः अर्जुनः तत्र निर्णयं कर्तुं न शक्नोति, अतः सः निर्णये करणे शक्तिः नास्ति इति तत्र ज्ञायते। So he doesn't know how to decide whether to fight or not to fight. तत् प्रथमम्। अत्र कैः अत्र व्याख्यातृभिः तत्र उच्यते क्वचित्, अत्र if you ask the question like according to Arjuna, both the things are equal. Atra edva, because he is in the confused state, because for him both are equal. That's why he is having confusion. If there is a viveka, if he can distinguish one from other one, then he would have decided which one is correct and he would have done it. So for him at this point, both are equal. So why winning against the Dhartarashtras is same as dying with them, is because that's where the second part of the shloka is explained. So even after killing the Dhartarashtras, there is no use in living, because for whomever we are going to get all the Rajyam, they themselves are not going to live after that. So with that, why we have to fight and win? So तथा तस्य प्रश्नः अस्ति कारणेन तथा सः चिन्तयति। सो अतः उभयोः अपि साम्यपक्षः वर्तते इत्यपि केचन। सो ततः तत्र तस्य भ्रमः भवति। So first thing is because of moha, he doesn't have ability to distinguish between these two, and he makes both of them equal because of wrong application of dharma. That is what explained in the second part of this shloka. एतत् सर्वं भवन्तः स्वयं पठितुं शक्नुवन्ति इति मन्ये। अत्र ननु इत्यस्मात् आरभ्य सिद्धम् इत्यर्थः तत्सर्वम् अस्माभिः अधुना चर्चितम्। अत्र यः अवशिष्टः भागः अस्ति अस्मिन् व्याख्याने, तद्वयं प्रायशः नाम श्लोकविचारसमये वयं चिन्तनं तत्र पठामः। So this second part is something related to the later section. We will talk about it later. But so whatever we discussed, it's all there in this first part of this Vyakyanam and other Vyakyanams also. Thank you for watching this video. If you have any feedback or suggestions, you can fill in the feedback form in the description. If you have any comments or if you have any questions, you can post them in the comment section below. If you like this session, like this video and share this video with your friends and interested people. And please subscribe to this channel Sanskrit.today to watch more videos like this. Dhanyavadaha. Vayam punaha milishyamah.